नमस्काराः। इदं संसद टीवी स्वागतं भवतां सर्वेषाम् अस्माकं विशिष्टे कार्यक्रमे लोकतन्त्रस्य जननी भारतम्। यदा लोकतन्त्रस्य जननी एतादृशं वार्ता अस्माकं मनसि आगच्छति चेत् एकवारं वेदात् एतावत् पर्यन्तं सम्पूर्णशास्त्रे अथवा घटनाक्रमे अस्माकं चिन्तनं प्रचलति। वेदे कथम लोकतन्त्रस्य चर्चा अस्ति, आरण्ये कथम अस्ति, आरण्यक शास्त्रे ब्राह्मणे च, तदनन्तरं कौटिल्यस्य अर्थशास्त्रे, पाणिनि पतञ्जलि च एतादृशं ग्रन्थे, अनन्तरं बौद्धग्रन्थे, जैनग्रन्थे, तत् पर्यन्तम् अस्माकं संविधाने एतादृशं चर्चां कर्तुं मया सह इदानीम् एकः विद्वान् जनः अपि अस्ति। तस्य नाम प्रोफेसर् देवी प्रसाद त्रिपाठी अस्ति। सः महोदयः पूर्वम् उत्तराखण्ड विश्वविद्यालये कुलपति आसीत्। इदानीं पीठाध्यक्षः अस्ति। सः वेदांग विभागस्य लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय डीन इति कथ्यते। महोदयः भवतः बहु स्वागतम्। नमो नमः। भारतस्य यदा चर्चा करोति, कोऽपि चर्चा करोति चेत् ज्ञान विज्ञान संपूर्ण परंपरा दृश्यते चेत् लोकतन्त्रस्य परंपरा अपि अत्रैव दृश्यते। अतः एव जनाः वदन्ति भारतं लोकतन्त्रस्य जननी। महोदयः, भारतं लोकतन्त्रस्य जननी अस्ति। कथम् अस्ति, कथं जनाः वदन्ति, किं वदन्ति, किं दृष्ट्वा वदन्ति। अतः अहं चिन्तयामि यत् भवन्तः सम्यक् रूपेण उत्तरं दातुं शक्नुवन्ति। भवतः सम्यक् उक्तं। भारतं लोकतन्त्रस्य जननी। लोकतन्त्रस्य अभिप्रायः राज्ये प्रशासनिक व्यवस्थायां लोकस्य समावेशः अधिकतरः यदि स्यात् तर्हि लोकतन्त्रं भवति। प्रायः जनाः कथयन्ते यत्र शासकः भवति वा यः नृपः भवति तस्य शासनं प्रचलति, परन्तु अस्माकं संस्कृतौ वा अस्माकं साहित्ये प्रायः वेदे वेदोत्तर साहित्ये सर्वत्र दृश्यते यत् राजा वा नृपः तत्र निरङ्कुशः नास्ति। अर्थात् नृपोपरि प्रजायाः वा लोकस्य नियन्त्रणम् अस्ति। तदेव लोकतन्त्रं भवति। अर्थात् लोकस्य शासनस्य अभिप्रायः लोकानां मतानां वा लोक दृष्ट्वा यत् शासनं भवति तदेव लोकतन्त्रम्। प्रायः दृश्यते वेदेषु सर्वत्र लोकतन्त्रस्य प्राधान्यं सर्वत्र दृश्यते। एकवारम् अहं चिन्तयामि चेत् यथा वेदस्य चर्चा भवति तत्र एकः राज्ञः आसीत्, सुदासः। 10 राजानां तेन सह युद्धम् अभवत्। युद्धानन्तरं सः विजयी अभवत्। किन्तु राजानां 10 राजानां मूलोच्छेदं न कृतवान्, अपितु एकवारं सभां कृत्वा समितिं कृत्वा सर्वं पृष्टवन्तः कि यत् उत्तमं तद् करणीयम्। हाँ, एकवारम् एतस्य चर्चां भवान् अपि करोतु, अग्रे अपि। भवता सम्यक् उक्तं। प्रायः दिवोदासः वा अन्यत्र तत्र वेदेषु बहुषु स्थलेषु एतादृशं वर्णनं प्राप्यते। यथा तत्र अन्यः प्रसङ्गः अपि दृश्यते। प्रायः ऋग्वेदे 10ममण्डलोत्तरं वा 10ममण्डले तत्र
वर्णनं मिलति ऋजस्रवा ऋषिः कश्चनः अस्ति, तस्य दोहित्रः अस्ति, तस्य दोहित्रः कथयति कि अहम् इन्द्रस्य शासनं न स्वीकरोमि। अस्तु। तदनन्तरं जनाः पृच्छन्ति कस्य शासनम् अभिरुच्यते भवताम्? तेन उक्तम् इन्द्रस्य शासनं न स्वीकरोमि, वरुणस्य शासनं यदि स्यात् तर्हि सम्यक् भविष्यति। तत्र विवादः जातः। विवादः उत्तरोत्तरं वर्धितं भूत्वा अन्ते सर्वे जनाः मिलित्वा तत्र सर्वेषां ऋषीणां समावायः तत्र ते सर्वे तत्र आगत्य मिलित्वा समिति जाता। समितो निर्णयः भवति प्रत्येकस्य अस्मिन् सन्दर्भे किं मतं वा अभिमतम् अस्ति उपस्थापयन्तु। तदनन्तरं निर्णयः भविष्यति। तस्याः सभायाः अध्यक्षः तदा कश्चनः ऋषिः ब्रह्मा इति भवति। निर्णयः करोति ब्रह्मा, अर्थात् ब्रह्मा सभायाः अध्यक्षः। तत्रैव सर्वेषां विचाराः आगच्छेयुः। विचारानन्तरं निर्णयः भविष्यति। अयं प्रसङ्गः अस्ति ऋग्वेदस्य। तत्र अन्यः अपि वर्णनं मिलति यदा सिन्धुनदी भारतस्य मध्ये प्रचलति। एवं वा? अर्थात् सिन्धुनद्योः पश्चिमभागेपि भारतम् एव आसीत्, पूर्वेपि भारतम् एव आसीत्। तो किं नाम? पूर्वभागस्य नाम आसीत् आर्यावर्त, पश्चिमभागस्य नाम आसीत् आर्यायन। तो आर्यायन मध्ये किं वर्णनं मिलति, आर्यावर्त मध्ये किं वर्णनं, तत्रैव बहु विवादः जातः। अनन्तरं अनन्तरं निर्णयः जातः पूर्वभागस्य यः अधिदेवः भविष्यति वा पूर्वभागे इन्द्रस्य राज्यं भविष्यति वा इन्द्रस्य पूजा भविष्यति, पश्चिमभागे वरुणस्य भविष्यति। अर्थात् ऋजस्रवा ऋषेः यत् पुत्रः दोहित्रः आसीत् तेन विवादः कृतः। तत्र ब्रह्मा वा सर्वेषां ऋषीणां मध्ये निर्णयः जातः। निर्णयानन्तरं पूर्वस्थानीयदेवः तत्र इन्द्रः, पश्चिमस्थानीयदेवः तत्र वरुणः। आर्यावर्ते इन्द्रः, आर्यायने वरुणः एवं वा इति जातम्। उत्तरोत्तरम् आर्यायन परिवर्तनं भूत्वा तत्रैव एकं वर्णनम् अन्यदपि आगच्छति। सिन्धुनद्याः पूर्वभागे समिति भवति। तत्र निर्णयं किं भवति, पारस्थानीयदेवः, अर्थात् पारस्थानीयदेवः अर्थात् सिन्धुनदीतः पारे पारस्थानीयदेवः, सिन्धुनदीतः पूर्वे अर्थात् सिन्धुस्थानीयदेवः। तो सिन्धुस्थानीयदेवः कः? इन्द्रः। अर्थात् आर्यावर्तस्य वर्णनं यत्र आगच्छति तत्र आर्यायनस्य यत्र वर्णनम् आगच्छति, तो आर्यायनं भवति पारस्थानीयम् और आर्यावर्तः भवति सिन्धुस्थानीयम्। अनन्तरम् एव तत्र आगच्छति सिन्धुस्थानीयम् एव तत्र हिन्दुस्थानीयं भवति। हिन्दुस्थानीयम् एव तत्रैव अग्रे गत्वा तत्र हिन्दुस्थानम् इति भवति। पारस्थानीयं तत्र भवति पारस् इति भवति। अनन्तरं तत्र वर्णनं तत् मिलति। परन्तु इदं वर्णनं सर्वम् अस्ति ऋग्वेदस्य 10 स्कन्धे तत्र मिलति। अत्र प्राधान्यम् अस्ति केवलं लोकतन्त्रस्य, अर्थात् यस्य कस्यापि विवादस्य निर्णयः केवलं समितो भवति। समिते अनन्तरं किमपि विवादः नास्ति। ब्रह्मा द्वारा यत् किमपि तत्र निर्णयः कृतः तत् सर्वेषां कृते स्वीकरणीयः
वा स्वीकृतः अस्ति, तदनन्तरं व्यवस्था तत्र जाता। अर्थात् अत्र कथनस्य अभिप्रायः अस्ति, वैदिककाले सर्वत्र यथा भवद्भिः उक्तं दिवोदासीत् इत्यस्मिन् प्रसंगे, अत्र अस्मिन् प्रसंगे या मया उक्तम्, अन्यत्रापि तत्र सर्वत्र यदि कुत्रापि यदि विवादः भवति चेत् या कस्मिन्नपि पक्षौ यदि निर्णयः न भवति कस्मिन्नपि पक्षे, तत्र समितौ सर्वेषां आवश्यकता भवति, समिते गत्वा तत्रैव निर्णयः भवति स्म। एकं पुस्तकम् अस्ति, आम्, धर्मपाल महोदयस्य पंचायती राज्य, पंचायती राज्ये तथैव परिलक्षितः यत् समिति भवति, समिति ऋग्वेदे अपि अस्ति, समिति अग्रे अपि अस्ति, उत्तरवेदे अपि अस्ति, तत्र उत्तरसाहित्ये अपि अस्ति, तत् परम्परा, सा परम्परा एव परिलक्षिता तत्र। तथा एव वेदकालात् वा वैदिककालात् अद्यावधि अपि प्रायः लोकतन्त्रे किं भवति, कस्मिन्नपि विषये कस्मिन्नपि विवादे समितो गच्छतु, समिति यदि भविष्यति वा समितेः निर्णयः भविष्यति। अर्थात् अस्माकं देशे वा अस्माकं प्राचीन भारते वा अस्माकं वैदिककाले केवलं निर्णयः स्वीकरणीयः समिते यदि निर्णयः स्यात्, समिते यदि निर्णयः भवति तदेव निर्णयः स्वीकरणीयः, अन्यत् कुत्रापि यदि निर्णयः भवति स्वीकरणीयं नास्ति। कारणं किमस्ति, वेदे बहवः ऋषयः सन्ति, केवलं तत्र एकः नास्ति। वा वेदे वा वेदोत्तरसाहित्येपि एकस्य पार्श्वे पङ्क्तिबद्धाः केऽपि न भवन्ति, तेषां सर्वेषां विचारः भिन्ना भिन्ना, अर्थात् मुण्डे मुण्डे मतिर्भिन्ना, परन्तु सर्वेषां सम्मतो वा बुद्धौ किमस्ति, केवलं सभायाम् उपस्थापनीयं। सभायां यदि उपस्थापनानन्तरं निर्णयः तत्रैव भवति, तत्र निर्णयः अपि कथं भविष्यति, सर्वेषां सहमति यदि स्यात्, अस्मिन् निर्णये सर्वेषां सहमति अस्ति न वा, यदि नास्ति चेत् कश्चन कस्य विवादः अस्ति वा कः कथिष्यति कि मम सहमति नास्ति अस्मिन् प्रसंगे, पुनः अग्रिमे वा तत्र निर्णयः भवति कि अग्रिमसमितौ अस्मिन् सन्दर्भे पुनः विचाराः भविष्यन्ति, सर्वे श्रुत्वा वा सर्वे पठित्वा आगच्छतु वा सर्वे निर्णयं कृत्वा अत्र आगत्य निर्णयं भविष्यति इति तत्र सर्वे जनाः स्वीकुर्वन्ति। वैदिककालात् अद्यावधि यावत् अनेन तत्र सर्वेषां सम्मतिः अस्ति, तदेव लोकतन्त्रम्। उत्तरवर्ती काले रामायणे अपि तथैव दृश्यते वा महाभारते दृश्यते, अनन्तरं बौद्धसाहित्ये तु वर्णनम् आगच्छति, सम्प्रति पाटलिपुत्रस्य वा पटनायाः उत्तरे वा दक्षिणे तत्र लिच्छवीनां राज्यम् आसीत्, ततो लिच्छवीनां राज्ये तु लोकतन्त्रस्य बहवः चर्चा आगच्छति। हाँ, सत्यमेव। यदा स्वबोध कर्तुं दिनकर महोदय भारतस्य जनानां प्रति उक्तवान्, उत्तिष्ठ जाग्रत, तू पूछ अवध से राम कहा, वैशाली के भग्नावशेष से पूछ लिच्छवी शान कहा, तथा कुर्वन्ति ते। आमां, लिच्छवीनां तो प्राधान्यं तत्र आसीत्। लिच्छवीनां मध्ये लोकतन्त्र गणराज्यम् आसीत्, तत्र लोकतन्त्रस्य वा प्रजातन्त्रस्य प्राधान्यम् आसीत्। अर्थात् तत्र 7,000 उत्तर 700 वा 770 अर्थात 7,777 प्रतिनिधि उनकी सभा में होते थे। तावत् बृहत् सभा आसीत्, बृहत् सभा भवति तत्र। तत्र गत्वा तत्र निर्णयः भवति कि अस्मिन् प्रसंगे किं करणीयम्, अस्मिन् प्रसंगे किं करणीयम्। यदि कश्चन तत्र विवादः आगच्छति, प्रथमदृष्ट्या समितो गच्छति, तत्र न्यायाधीशस्य पार्श्वे गच्छति, न्यायाधीशात् अनन्तरम् उत्तरोत्तरं गत्वा अन्तिमे समये राज्यस्य पार्श्वे गच्छति, राज्ञः यः समिति भवति तत्र अस्य निर्णयः भवति स्म। अनन्तरमेव यः निर्णयः तत्र तैः विहितं तदेव सर्वसम्मतं निर्णयं भवति। तत्र बुद्धेन स्व शिष्यं प्रति कथितं, भगवतः बुद्धस्य शिष्यः आसीत् तथागतः।
तथागतः तत्र कथयति कि लिच्छवीनां राज्ये तु बहु सम्यक् मनस्विता अस्ति, तत्र किमपि विवादः न भवति, केषामपि शक्तिः नास्ति तत्र युद्धकरणस्य वा विवादकरणस्य, तत्र सर्वेषां निर्णयः तु सभायां भवति प्रथमः। अनन्तरं किम् आगच्छति, सभायां तु भवति, परन्तु सभायाम् अपि एकमतौ यदि सर्वे भवन्ति तदनन्तरमेव तत्र स्वीकरणीयः निर्णयः भवति। तदनन्तरं सः कथयति तेषां राज्ये विज्जि व्यवस्था अर्थात तत्र लिच्छवीनां यत् संविधानं भवति स्म वा लिच्छवीनां यद् विधानम् अस्ति, दण्डविधानं, राज्यविधानं, सभाविधानं यदपि भवति, तेषाम् आज्ञा वा तेषां सर्वेषां कृते तेषाम् अनुपालनम् आवश्यकं भवति। तदनन्तरं तेषां राज्ये वृद्धानां सेवा वा वृद्धानाम् अपमानं कुत्रापि न करणीयम्। वृद्धानां तत्र सर्वाधिकं सम्मानं वृद्धानां तत्र आसीत्। अस्माकं शास्त्रे अपि उक्तम् अस्ति। तदनन्तरं तत्र वृद्धोऽपि सेवने चत्वारि तस्य वर्धन्ते आयुर्विद्याय केवलं, सत्यमेव। परन्तु तत्र पुनः आगच्छति, तत्र अनन्तरं स्त्रीणां सम्मानं, लिच्छवीनां गणराज्ये स्त्रीणां वृद्धानन्तरं स्त्रीणां सम्मानं सर्वोत्तमम् आसीत्। यथा अस्माकं वैदिक कालेपि तथैव आसीत्, अस्माकं पुराण कालेपि तथैव आसीत्, परन्तु उत्तरोत्तरं परन्तु बौद्धकाले लिच्छवीनां सभायां स्त्रीणां सम्मानं सर्वाधिकम् आसीत्। तदनन्तरं चैत्यस्य अभिप्रायः तत्र आसीत् धर्मस्थानानाम्, अर्थात् यत्र अस्माकं तत्र धर्मस्य व्यवस्था भिन्ना भिन्ना। धर्मस्य अभिप्रायः तद् सम्प्रति तु धर्मस्य सन्दर्भे धर्म इति रिलिजन् भवद् जनानां समक्षे आगच्छति, तत्र गत्वा एव विवादः भवति। पर धर्मः मूलरूपेण धर्मस्य स्थापना अर्थात् कर्तव्यस्य स्थापना, तद् धर्मस्थान वा यत्र समिति भवति, यत् विवादः यत्र तत्र सर्वेषां नियमानाम् अनुपालनं भवति, अर्थात् विधि नियमानाम् अनुपालनं यत्र भवति तदेव धर्मः। यद् अस्माभिः पूर्वं लिखितं तस्य तेषाम् अनुपालनमेव तत् करणीयम्। यथा धर्मशास्त्रं भवति तथैव दण्डशास्त्रं, विधिशास्त्रम्। अब धर्म पालनीयम्, एतद् अर्थं रिलीजन पालनीयं नास्ति, न भवति, केवलं तत् विधि पालनीयं, नियमपालनं। तो तत्र तेषां धर्मस्थानानां वा यत् धार्मिकाश्चैत्याः भवन्ति तेषाम् अनुपालनं, उत्तरोत्तरं धार्मिकजनानाम् अनुपालनं, ते सर्वेषां तत्र सम्मानम् आसीत् और एतेषां सर्वेषां विचारः महत्वपूर्णाः तत्र भवन्ति स्म। तो लिच्छवीनाम् उत्तरोत्तरं लिच्छवीनाम् एकः स्पष्ट प्रसङ्गः तत्र आगच्छति। ततो लिच्छवीनाम् उत्तरपार्श्वे आसीत् विदेहस्य राज्यं वा मिथिला, यत्र जनक नाम्नि राज्ञः भवति। जनक कोऽपि एकः राज्ञः न आसीत्, नास्ति तत्र। 24 राज्ञः इति जनक तो तत्र परंपरा आसीत्, सत्य परंपरा आसीत्, ज्ञानस्य परंपरा तत्र आसीत्। राजऋषि रूपेण, राजा अपि अस्ति, ऋषिः अपि अस्ति। तत्रापि लोकतन्त्रस्य पूर्ण व्यवस्था आसीत्। तस्य पश्चिमपार्श्वे मल्ल संस्कृति आसीत् वा तत् मल्लानां मध्येपि तत्र पूर्णरूपेण व्यवस्था आसीत्। सम्प्रति यत्र वयं स्मः, यथा देहल्यां वा देहल्या हरियाणा पञ्जाब मध्येपि अस्मिन् परिक्षेत्रेपि लोकतन्त्रम् आसीत्, अर्थात् योद्धेय ते महाजनपद आख्याते स्म, तदेव। तो अत्र अपि ये योद्धेयानां यत् साम्राज्यम् आसीत् तत्र अपि लोकतन्त्रस्य प्रजातन्त्रस्य सम्यक् अनुपालनं भवति स्म। केचन जनाः तु कथयन्ति कि प्रायः महाभारतस्य ये अवशेषाः सन्ति वा महाभारतकाले अपि तत्र युधिष्ठिरस्य राज्ये अन्तिमसमये युधिष्ठिरस्य राज्येपि सम्पूर्णतया लोकतन्त्रम् आसीत्। तस्य एव आधारभूतः योद्धेयः अपि तत् सन्ति। तो इति उक्त्वा अहं कथयामि, प्रायः भारतवर्षे वा लोकतन्त्रस्य सर्वत्र चर्चा अस्ति। अस्माकं देशे
अस्माकं साहित्ये अस्माकं संस्कृतो सर्वत्रं लोकतन्त्रम् आसीत्। बिना लोकतन्त्रेण कुत्रापि व्यवस्था न चलिष्यति। केवलम् एकस्य व्यक्तेः अनुकरणीयं वा एकः एव अनुकरणम् आदेशपालनम् एकस्य आदेशपालनस्य कुत्रापि न भवति सत्यमेव। अर्थात केवलं समीते वा जनानां बहुजनानां यदि तत्र निर्णयः अस्ति तत्र सर्वेषां कृते स्वीकरणीयः। यदि एकस्य आदेशः तत्र अस्ति तत्र भारतीय संस्कृतौ कुत्रापि स्वीकरणीयः नास्ति। अस्माकं अनेन कारणेन अत्र अस्माकं देशे वाद इति करणीयं। वादस्य अभिप्रायः भवति एकस्य जनस्य विचारः। अर्थात अस्माकं देशे एकस्य जनस्य कस्यापि विचारः न स्वीकरणीयः। सर्वेषाम् अस्ति चेत् तर्हि स्वीकरणीयः। तथैव यथा आङ्ग्लभाषायाम् इज्म भवति, हिंदी अन्यत्रम् आगच्छति, वाद इति आगच्छति। तर्हि वाद यत्र कुत्रापि यदि युज्यते चेत् अस्माकं कृते न स्वीकरणीयः। यदि परन्तु विचारः यदि स्वीकरणीयः, बहूनां विचाराः सन्ति, बहवः विचाराः सन्ति, समितो अस्य निर्णयः जातः, तदनन्तरं स्वीकरणीयः। अस्माकं संविधानम् अस्ति। संविधानस्य द्वितीयचित्रं वेदस्य एव, मण्डलस्य एव। आमां तत्र मण्डलस्य एव चर्चा अस्ति, सभासमितौ चर्चा अस्ति। अद्भुतम् अस्ति तत्। भवद्भिः सम्यक् उक्तं। संविधानम् अस्माकं प्रायः यदि कथति चेत् यथा पूर्वम् अस्माकं स्मृतिग्रन्थाः भवन्ति स्म तथैव सम्प्रति अस्माकं संविधानम् अस्ति। अर्थात् संविधानम् अस्माकं भारतवर्षस्य सम्प्रति धर्मग्रन्थः अस्ति। अर्थात् तत्र यत् कर्तव्यानि सन्ति, यत् ये नियमाः तत्र सन्ति, तेषाम् अनुपालनं सर्वेषां कृते आवश्यकम् अस्ति। तेषाम् अनुपालनं वा तेषां तत्र यत्र कुत्रापि किमपि लिखितं चेत् तत्र अस्माकं कृते विधानम् अस्ति। धर्मग्रन्थः इत्युक्ते कर्तव्य प्रति आह्वानम्। यत् नियमः अस्ति, विधिः अस्ति, कार्यप्रणाली अस्ति, तस्य कृते आह्वानम् अस्ति। न्यायपालिका, विधायिका, कार्यपालिका, तेषां कार्याणि किं सन्ति तस्य प्रति आह्वानं, तद् धर्मग्रन्थम्। धर्मस्य अभिप्रायः कर्तव्यपालनं। तो कर्तव्यानि कानि सन्ति वा कर्तव्ये किम् आगच्छति वा अस्माकं देशस्य का स्थितिः अस्ति वा अस्माकं विधानं किम् अस्ति, तत् सर्वं सम्यक् विधानं यत्र अस्ति वा यत्र भवति तदेव संविधानम् आगतं। तो विधानं किम् अस्ति वा तत्र सम्यक् विधानं किम् अस्ति, तो समीचीनं विधानं वा सम्यक् विधानं यद् भवति तदेव अस्माकं संविधानम् अस्ति। तो सम्प्रति अस्माकं संविधानम् एव सर्वोपरि ग्रन्थम् अस्ति, अस्माकम् एव धर्मग्रन्थः। सत्यमेव। अतः एव यत् सम्यक् रूपेण विचार कर्तुम् उपविशन्ति जनाः, सभा, समिति, संसद् इति संसद् इति अस्माकं शास्त्रेषु विद्यते। सः शब्दः एव अत्र आगतः। सम्यक्। एक चर्चा इतोपि अस्ति दशरथमहोदयस्य। सः उक्तवान्, अस्तु अहं तु चिन्तयामि रामः बहु उत्तमः, आमां, किन्तु भवान् चिन्तति वा न वा, अथवा भवतः चिन्तनम् अग्रे यद् किमपि अस्ति चेत् वदतु। यदि ते मे अनुरूपार्थं मया साधु सुमन्त्रितं भवन्तो मे मन्यांतां कथं वा कर्माम्यहम्। कथं करणीयमिति भवन्तः वदतु। तद् लोकतन्त्रस्य एतादृश उदाहरणं सम्भवतः संसारे सामान्यतः एतादत् पुरातनतया उदाहरणं न विद्यते एव इति अहं चिन्तयामि। प्रायः किं तत्र वर्णनम् अस्ति, दशरथः नृपः अस्ति, रामः अग्रिमः तत्र उपनृपः भविष्यति, अर्थात् युवराजः भविष्यति। सत्यमेव। युवराजसन्दर्भे तत्र कार्यक्रमाणि प्रचलन्ति, परन्तु झटति तत्र नृपस्य समक्षे एकं वर्णनम् आगच्छति, भवद्भिः पूर्वम् एतादृशं विहितम्। अर्थात् नृपस्य समक्षम् आगतं। यदि आगच्छति चेत् सम्प्रति किं करणीयं, तत्र राज्ञः वदति
एतादृशं तु वर्णनम् आगतं, परन्तु सम्प्रति समीचीनं समयः नास्ति। द्वितीयपक्षतः तत्र वर्णनम् आगच्छति, सम्प्रति तदेव करणीयं, परन्तु यदा रामस्य पार्श्वे पिष्यः गतः, रामेण तत् किं कृतं? रामेण कृतं तत्र आज्ञा कस्य अस्ति? पितोः आज्ञा तु अस्ति एव, परन्तु नृपस्य विधानं किम् अस्ति? तत्र नृपस्य आज्ञाया पालनम् अस्माकं कृते सम्प्रति सर्वोपरि अस्ति। विधानम् आसीत्, आज्ञा नास्ति। आज्ञा विधानम् आसीत्, नहीं आज्ञा नास्ति, पर विधानम् आसीत्। आज्ञा द्वितीयक आसीत्, जातं न जाने, किन्तु विधानम् आसीत्। नृपस्य आज्ञा आदेशः, आज्ञा अपि न, नृपस्य आदेशः विधानम् अस्ति। नृपस्य आदेशः एव विधानं भवति। अतः लोकतन्त्रस्य पालनम् एव, वस्तुतः नृपस्य आज्ञा पालनम् इत्युक्ते प्रजानाम् आज्ञा सा, प्रजानाम् आज्ञा पालनं प्रायः किं भवति, प्रजानां प्रतिनिधिः नृपः भवति, सत्यमेव। और तत्र परन्तु तत्र एकः अन्यः वर्णनमपि मिलति, सम्प्रति लोके नृपः एव देवः भवति, अर्थात् नृपः एव सर्वोपरि भवति, तस्य आदेशः सर्वेषां कृते स्वीकरणीयः। तदेव रामेण अपि तदेव कृतं, किमपि तत्र विवादः न कृतः, किमपि तत्र किमपि विवादः न कृतः वा किमपि तत्र विमत्ति न जातः, केवलम् आज्ञानुपालनं कृतम्। एतावत् पर्यन्तं वयं दृष्टवन्तः यत् न केवलं विज्ञानस्य अवधारणा भारतीयः अस्ति, न केवलं टेक्नोलॉजी भवति किल, प्रौद्योगिकी तस्य अवधारणा भारतीयः भवति, न केवलं दर्शनशास्त्रस्य, न केवलम् अध्यात्मस्य, लोकतन्त्रस्य अवधारणा अपि भारते एव उद्भूतः, विश्वं प्रति गतः। अतः विद्वांसः प्रोफेसर देवी प्रसाद त्रिपाठी महोदय अत्र आगत्य बहु सम्यक् विश्लेषणं कृतं, भवतः कृते बहु बहु धन्यवादः। अस्मिन् कार्यक्रमे एतावदेव, पुनर्मिलामः, नमस्काराः। नमो नमः।